ओम शुक्लां वरधरं विष्णुं शिशूर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशितां कुरुवे तर्कसङ्ग्रहदीपिकाम् वंदे गुरुम शिवम सांबम दक्षिणामूर्तिमभ्युजं यद्वंदने मंदोपि विन्देत् गुरुसमानताम्। पूर्वस्मिन् पाठे सुवर्णस्य तैजसत्वम् इति दीपिकाम् अनुरुध्य तत् समाप्तम्। इदानीं नीलकंठीम् अनुरुध्य किञ्चिदिव पश्यामः किमस्ति इति। अत्र त्रादौ किमुक्तमासीत्, सुवर्णं पार्थिवं पीतत्वात् गुरुत्वात् हरिद्रादिवत् इत्युक्तं। तत्र पीतत्वात् अनन्तरं गुरुत्वात् इति हेतुः हेतुद्वयं स्वीकृतं। तस्य गमकमुच्यते। किमर्थं तथा उक्तम् इत्युक्तौ, पार्थिवत्वसाधकं पीतत्वहेतुमुक्त्वा तेजस्त्व अभावसाधकं हेतुमाह। इदानीं पार्थिवत्वसाधकम् इत्येव न, अपि तु इदं तैजसमपि न भवितुमर्हति इति इत्यपि साधनीयमस्ति। न केवलम् अत्र चिकीर्षितं किमित्युक्तौ पूर्वपक्षिणां तावत् तत्र सुवर्णं तैजसं न इत्यपि साधनीयं, पार्थिवमित्येव न किन्तु तैजसमपि न इत्यपि वक्तव्यं खलु। अतः द्वितीयः हेतुः गृहीतः तत्र गुरुत्वात् इति। तदेव उच्यते, पार्थिवत्वसाधकं पीतत्वहेतुमुक्त्वा तेजस्त्व अभावसाधकं हेतुमाह गुरुत्वादिति। एतेन इत्यारभ्य इदानीं तेन किं भवति, एतेन इति ग्रन्थेन तावत् अस्य प्रयोजनान्तरमपि द्योत्यते। नाम किं दर्शयन्ति, गुरुत्वादिति हेत्वन्तरस्य अनुधावनस्य प्रयोजनान्तरमपि अस्ति एतेन। सुवर्णस्य तेजसः विजातीयपीतरूपं स्वीक्रियते पीतं सुवर्णम् इत्यादि अबाधितप्रतीतिबलात् एवञ्च तैजसत्वस्य निर्बाधतया पृथिवीत्वं न सिध्यति इति कस्यचित् भ्रान्तिर्निरस्ता। नाम यदि गुरुत्वादिति हेतुः न स्वीकृतः, केवलं सुवर्णं पार्थिवं पीतत्वात् इति साधितं, तर्हि केनचिदेवं वक्तुं शक्येत यत् अभास्वरशुक्लरूपमेव तेजसि विद्यते इति नास्ति। तत्र विजातीयपीतरूपमपि तेजसि अङ्गीक्रियते। यथा वह्नौ अपि पीतरूपवत् कश्चन किञ्चित् रूपं तत्र विजातीयं रूपं दृश्यते, यदन्यत्र नैवोपलभ्यते। अतः एवमेव सुवर्णेपि तादृशमेव, नाम तथाविधमि, नाम तादृशमिति इत्यस्य मम कः आशयः इत्युक्तौ, सुवर्णे यादृशं पीतरूपं विद्यते तदन्यत्र नास्ति। तर्हि अतः किं क्रियते, सुवर्णस्य तेजसः विजातीयपीतरूपं स्वीक्रियते। तेजसः सुवर्णस्य इत्युक्तं तैजसस्य, तैजसः इत्यासः तैजसस्य इति वक्तुं शक्यते खलु, तैजसम् तैजसस्य सुवर्णस्य इदानीं विजातीयपीतरूपं स्वीक्रियते। कथं स्वीक्रियते, पीतं सुवर्णम् इति प्रतीतिरस्ति, सुवर्णं तैजसमित्यङ्गीक्रियते, पीतं सुवर्णम् इति प्रतीतिरस्ति। अतः तत्र विजातीयमेव तद्रूपं स्वीक्रियते। तच्च रूपं नाम सुवर्णे उपलभ्यमानं यत् पीतरूपं तत् किञ्चित् विलक्षणमेव अस्ति, अन्यत्र नैव दृश्यते इति अङ्गीकृत्य तच्च रूपं तैजसद्रव्यस्य अङ्गीक्रियते सुवर्णस्य इति मया कल्प्यते। तेन किं जायते, सुवर्ण इति एवञ्च तैजसत्वं यदस्ति तत् सुवर्णे निर्बाधं, नाम तस्य बाधः नास्ति। तथा च किं जातं, पीतत्वहेतुः यः उक्तः सः पृथिवीत्वसाधको न भवितुम् अर्हति। नाम व्यभिचारी सः, यतः पृथिवीत्वाभाववति तैजसे सुवर्णेऽपि तत् पीतरूपं विद्यते। अतः व्यभिचारिणा तेन हेतुना तत्र पार्थिवत्वं नहि साधयितुं शक्यते इति कस्यचित् भ्रान्तिः इति उच्यते। पीतं सुवर्णमित्याद्यबाधितप्रतीतिबलात् एवञ्च तैजसत्वस्य निर्बाधतया पृथिवीत्वं न सिध्यति इति कस्यचित् भ्रान्तिः। तथा च कस्यचित् भ्रान्तिः,
इति एवं रूपेण पूर्वपक्ष संभवति तादृश पूर्वपक्षस्य निरासः अपि गुरुत्वेन हेतुना गुरुत्व हेतु अनुधावनेन तादृश पूर्वपक्षस्य अपि निरासः भवति इति उच्यते तेन किं जातमत्र इदानीं इत्युक्तौ पृथ्वीत्व साधक साधकः हेतुः पीतत्व पीतरूपमिति मास्तु पीतरूपेण तावत् तेजसत्वमेव तस्य सिद्ध्यति इति यः पूर्वपक्षः भवति सः पूर्वपक्षः गुरुत्वेन हेतुना निरस्तः भवति किमर्थं गुरुत्वं तैजसि कुत्रापि तेजसि नैव संभवति तेजसि गुरुत्वमेव नास्ति अतः तेन किं सिद्ध्यति पार्थिवत्वम् अपि सिद्ध्यति इति वक्तुं शक्यते अथवा तेजस्त्व अभावः इत्यपि सिद्ध्यति इत्यपि वक्तुं शक्यते अतः गुरुत्वात् इति हेत्वन्तरानुधावनं कृतम् इति मूलस्य आशयं वर्णयन्ति एते कस्यचित् भ्रान्तिर्निरस्ता तर्हि गुरुत्वं तयते तेजसि नास्ति इति कथं वक्तुं शक्यते इत्युक्तौ गुरुत्वं तु अप्रत्यक्षं नाम तेजसि अस्ति इति गुरुत्वम् इति तु नैव साधयितुं शक्यते तत्र शास्त्रमेव प्रमाणं भवति तत्र गुरुत्वस्य अप्रत्यक्षत्वेन तथा वक्तुम् अशक्यत्वात् यथा पीतरूपस्थले विजातीयं रूपं पीतरूपम् अङ्गीक्रियते तेजसि इतिवत् गुरुत्वं विजातीयं तेजस्य अङ्गीक्रियते इति वक्तुं न शक्यते तथा च अतीन्द्रियाणां विषयाणां निरूपणे अथवा तत्र तावत् प्रमाणं केवलं शास्त्रमेव भवितुमर्हति इत्यतः शास्त्रेण तु आद्यपतनासमवायिकारणं गुरुत्वमिति गुरुत्वस्य किञ्चित् लक्षणमुक्तं तच्च पृथिवी जलयोरेव तस्य अवस्थितिरुक्ता इत्यतः तत्र गुरुत्वेन हेतुना तु तैजसत्वं कथमपि साधयितुं नैव शक्यते इत्यतः तेन तु पार्थिवत्वम् अथवा तेजस्त्व अभावः एव सिद्ध्यति इत्यतः सुवर्णं न पार्थिवम् अथवा सुवर्णं पार्थिवम् अथवा सुवर्णं न तेजसम् इति वा सिद्ध्यति इत्येव भवति तथा वक्तुम् अशक्यत्वादिति दिक् जातम् इदानीं जातम् एतावत्पर्यन्तं सुवर्णस्य पार्थिवत्वम् एवं तेजस्त्व अभावश्च सिद्धः तदुत्तरं किं क्रियते इति चेन्न अत्यन्तानलसंयोगे सति घृतादौ द्रवत्वनाशदर्शनेन इत्यादिना तत्र कश्चन कार्यकारणभावः तत्र स्वीकृतः किमिति असति प्रतिबन्धके पार्थिवद्रवत्वनाश अग्निसंयोगयोः कार्यकारणभाव अवधारणात् अयञ्च कार्यकारणभावः कुत्र प्रयोजकः भवति किमर्थं कार्यकारणभावः अत्र उपस्थापितः इत्युक्तौ कार्यकारणभावस्तु अप्रयोजकशङ्का निवारणार्थम् उपस्थापितः इति उच्यते सुवर्णस्य पीतिम गुरुत्वाश्रयतः अतिरिक्तत्वं व्यवस्थापयितुम् अनुमाने अप्रयोजकशङ्का वारणाय कार्यकारणभावम् अनुकूलतर्कं व्यवस्थापयति अत्यन्तानलेति इति किमित्युक्तं सुवर्णस्य पीतिम गुरुत्वाश्रयतः अतिरिक्तत्वं व्यवस्थापयितुम् अग्रे आगच्छति खलु पीतिम गुरुत्वाश्रयः इति अत्यन्तानलसंयोगी पीतिम गुरुत्वाश्रयः इति अग्रे अनुमानप्रयोगः आगच्छति तत् कुत्र कस्य इत्युक्तौ पीतद्रव्यद्रवत्वनाशप्रतिबन्धकतया द्रवद्रव्यान्तरसिद्धौ इति अग्रे अस्ति द्रवद्रव्यान्तरसिद्धौ नाम तत्र अनुमानेन सिद्ध्यति इति आशयः तत्र अनुमानप्रयोगे अप्रयोजकशङ्कायां सत्याम् अप्रयोजकशङ्का नाम का इत्युक्तौ हेतुरस्तु साध्यं मास्तु इत्यप्रयोजकशङ्का तादृशशङ्कायाः निरासः अनुकूलतर्केण क्रियते यथा पर्वतो वह्निमान् धूमात् इत्युक्तं तत्र पर्वते धूमः दृश्यते तेन च वह्निरनुमीयते तत्र धूमः हेतुर्भवति वह्निः साध्यं भवति तर्हि तत्र धूमेन हेतुना वह्निः साध्यते वह्निः सिद्धः भवति वह्नेः सिद्धिः इत्यपि वक्तुं शक्यते तत्र आशयः कः वह्निरनुमीयते इति तर्हि तत्र तदुत्तरम् अप्रयोजकशङ्का सम्भवति पक्षे पर्वते धूमरूपहेतुरस्तु वह्निरूपसाध्यं मास्तु इति यदा अप्रयोजकशङ्का क्रियते
तादृश शंकायाः निवृत्तिः अथवा निरासः केन क्रियते इत्युक्तौ अनुकूलतर्केण। अनुकूलतर्कः कः सः इत्युक्तौ तत्र कार्यकारणभावः। कयोः कार्यकारणभावः? वह्निधूमयोः कार्यकारणभावः। वह्निः धूमं प्रति कारणं भवति, तर्हि कार्यं भवति धूमः। यदि तत्र वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात्। किमर्थं? तर्हि तत्र अनुकूलः तर्कः कः? वह्निधूमयोः कार्यकारणभावः एव अनुकूलस्तर्कः। तथा च अनुकूलतर्केण अप्रयोजकशङ्कायाः निवारणं क्रियते इति। तथा च अग्रे तावत् असति प्रतिबन्धके किम् अनुच्छिद्य अत्यन्तानरसंयोगे सति सत्यपि अनुच्छिद्यमान द्रवत्व अधिकरणत्वात् इत्यनेन हेतुते अधिकरणत्वे सति अनुच्छिद्यमान द्रवत्वाधिकरणत्वे सति गुरुत्वात् इत्यनेन हेतुना पीतिम गुरुत्वाश्रयः इति अत्यन्तानर संयोगी पीतिम गुरुत्वाश्रयः द्रवत्वनाश प्रतिबंधक द्रवद्रव्यांतर संयुक्तः इति अग्रे साध्यते। तर्हि तत्र हेतुरस्तु साध्यं मास्तु, नाम अत्यन्तानर संयोगे सत्यप्य अनुच्छिद्यमान किम् प्रतिबंध किम् एव अनुच्छिद्यमान द्रवत्व अधिकरणत्वे सति गुरुत्वादिति हेतुरस्तु साध्यं मास्तु। किमिति? पीति द्रवद्रव्यांतर द्रवत्वनाश प्रतिबंधक द्रवद्रव्यांतर संयुक्तः इति साध्यं मास्तु इति यदि अप्रयोजक शंका क्रियते तर्हि तत्र अयं कार्यकारणभावः तादृश शंकायाः निवृत्तौ उपयोगी भवति इति। अतः आदौ एव कार्यकारणभावस्य व्यवस्थापनम् अत्र क्रियते। तथा च घृतादौ द्रवत्वनाश तदेव अत्यन्तानर संयोगे सति घृतादौ द्रवत्वनाश दर्शनेन जलमध्यस्थ घृतादौ तन्नाश अदर्शनेन च असति प्रतिबंधके पार्थिव द्रवत्वनाश अग्नि संयोगयोः कार्य कारण भाव अवधारणात् किं सिद्ध्यति? सुवर्णस्य अत्यन्तानर संयोगे सति अनुच्छिद्यमान द्रवत्व अधिकरणत्वेन तस्य पार्थिवत्वं न उपपद्यते। इदानीं पश्यन्तु अत्र आदौ अत्र कार्यकारणभावः उक्तः खलु, तत्र एकैकस्य दलस्य सार्थक्यम् उच्यते यत् अत्यन्तानलेति इति। सुवर्णस्य पीतिम गुरुत्वाश्रयतः अतिरिक्तत्वं व्यवस्थापयितुम् अनुमाने अप्रयोजकशङ्का वारणाय कार्यकारणभावानुकूलतर्कं व्यवस्थापयति अत्यन्तानलेति सुवर्णस्येत्यादिः अनुमानप्रयोगस्तु इत्थमवसेयः सुवर्णं न पार्थिवम् असति प्रतिबन्धके अत्यन्तानलसंयोगे सति अनुच्छिद्यमान द्रवत्वाधिकरणत्वात् यन्नैवं तन्नैवं यथा पृथिवी इति। आदौ न पार्थिवम् इति साध्यते, सुवर्णं न पार्थिवं। किमर्थम् एवं रीत्या साध्यते? आदौ सुवर्णं पार्थिवम् इत्युक्तं खलु, सुवर्णं पार्थिवं पीतत्वात् गुरुत्वात् इत्युक्तम्। इदानीं तत् न पार्थिवम् इति तस्य विरुद्धम् अनुमानम् अत्र इदानीं क्रियते। केन? केन हेतुना? अत्यन्तानलसंयोगे सत्यपि अत्यन्तानलसंयोगे सति अनुच्छिद्य असति प्रतिबन्धके, इदमपि तत्र स्थापनीयं खलु, असति प्रतिबन्धके अत्यन्तानलसंयोगे सति अनुच्छिद्यमान द्रवत्वाधिकरणत्वात् इत्यनेन हेतुना। अत्र दृष्टान्तं किमपि नाम अन्वयदृष्टान्तं किमपि नास्ति, यथा इति दर्शयितुं किमपि नास्ति। यतः सुवर्णमेकमेव, नाम सुवर्णमित्यस्य सुवर्णमित्युपलक्षणं, सर्वं खनिजम् इदानीं पक्षे अन्तर्भूतमित्यतः यथा अन्यत् किञ्चित् चन्दनव किमुच्यते रजतवत् अथवा
लोहवत किमपि लोष्ठवत इत्यादिकम् अत्र किमपि वक्तुं नैव शक्यते। किमर्थं सुवर्णम् इत्यनेन सर्वमपि खनिजं यद्यदस्ति आकरजम् इति यदस्ति स सर्वोऽपि प्रकृते पक्षे अन्तर्भवति इत्यतः अन्यस्य दृष्टान्तत्वम् अत्र नहि उपपद्यते इत्यतः व्यतिरेके दृष्टान्तं तथा च अयं हेतुः केवल व्यतिरेकी हेतुः यन्नैवं तन्नैवं यथा पृथ्वी इत्यनेन व्यतिरेक हेतुः तत्र उच्यते। तर्हि किं जातं प्रथमम् अनुमानं भवति सुवर्णं न पार्थिवम् असति प्रतिबंधके अत्यन्तानलसंयोगे सति अनुच्छेद्यमान द्रवत्वाधिकरणत्वात् इति यन्नैवं तन्नैवं यथा पृथ्वी इति जातम्। इदानीम् अत्र हेतौ विद्यमानानां दलानां सार्थक्यम् उच्यते। हेतुक दलानां व्यभिचारादिवारकतया सार्थक्यं लक्षणघटकदलानां चेत् अतिव्याप्त्यादिदोषवारकतया सार्थक्यमिति हेतुगतदोषाणां चेत् व्यभिचारादि हेत्वाभासवारकतया सार्थक्यमिति वक्तव्यम्। तर्हि उच्यते अत्र जलमध्यस्थघृतादौ व्यभिचारवारणाय असति प्रतिबन्धकेति नाम असति प्रतिबन्धके इत्यनुक्त्वा केवलम् अत्यन्तानलसंयोगे सति अनुच्छिद्यमानद्रवत्वाधिकरणत्वात् इत्येव यदि हेतुरुच्यते तर्हि तत्र व्यभिचारः कुत्र किमन्तर्भावेण व्यभिचारः व्यभिचारः इति यदा उच्यते तदा किमन्तर्भावेण इति वक्तव्यम्। तत्र तर्हि अनुमानप्रयोगः कथं भवति सुवर्णं न पार्थिवम् सुवर्णं न पार्थिवं नाम पार्थिवत्वाभाववत् अत्यन्तानलसंयोगे सत्यपि अनुच्छिद्यमान द्रवत्व अधिकरणत्वात् इति अस्ति। तर्हि इदानीं साध्याभावः पार्थिवत्व अभावाभावः पार्थिवत्वस्वरूपः पार्थिवत्वम् इदानीं कुत्र अस्ति जलमध्यस्थकृतेऽप्यस्ति तर्हि पार्थिवत्वस्य साध्याभावस्य अधिकरणं जलमध्यस्थं घृतं तत्रापि अनुच्छिद्यमान अत्यन्तानलसंयोगे सत्यपि अनुच्छिद्यमान द्रवत्व अधिकरणत्वरूपहेतुरस्ति इत्यतः साध्याभाववद्वृत्तित्वाद् हेतोः व्यभिचाररूपदोषः अतः व्यभिचारवारणार्थम् असति प्रतिबन्धके इत्युक्तम्। असति प्रतिबन्धकं नाम किं तर्हि जलमध्यस्थघृतं प्रतिबन्धकसहितमस्ति प्रतिबन्धकाभावे सति इति तत्र वक्तुं नैव शक्यते किमर्थं तत्र जलमेव प्रतिबन्धकम् अस्ति अतः असति प्रतिबन्धके अत्यन्तानलसंयोगे सति अनुच्छिद्यमानद्रवत्वाधिकरणत्वं तु जलमध्यस्थघृते इति वक्तुं नैव शक्यते जलमध्यस्थघृतं प्रतिबन्धकसहितमस्ति इत्यतः प्रतिबन्धके सत्येव भवति तत् असति प्रतिबन्धके इति तत्र उपपादयितुं नैव शक्यते इति जलमध्यस्थकृताद्यन्तर्भावेण व्यभिचारवारणाय हेतौ असति प्रतिबन्धके इति स्थापितम् जातं वा। इदानीं जलमध्यस्थकृतादौ व्यभिचारवारणाय असति प्रतिबन्धके इति अनन्तरम् अग्निसंयोग असमानाधिकरणद्रवत्ववती घृतादौ व्यभिचारवारणाय अत्यन्त अनलसंयोगे सतीति इदानीं पुनः अत्यन्तानलसंयोगे सती इति किमर्थं तत्र विशेषणं दत्तं यदि तद् ननिवेशते असति प्रतिबन्धके अनुच्छिद्यमानद्रवत्वाधिकरणत्वात् इति हेतुर्भवति। तर्हि पृथक्तया जलमध्यस्थकृतम् इत्येव न अन्यत् घृतमपि यत् जलसहितं जलसम्बद्धं नाम असति प्रतिबन्धके नाम प्रतिबन्धकसम्बन्ध रहितमपि घृतं यत् सामान्यतया अस्ति तत्रापि अनुच्छिद्यमानद्रवत्वं द्रवत्वाधिकरणत्वम् अस्ति तत्र द्रवत्वं न निङ्क्ष्यति इत्यतः किं जातम् इदानीं साध्याभावः पार्थिवत्वरूपः तदधिकरणं केवलं घृतं तत्रापि असति प्रतिबन्धके अनुच्छिद्यमानद्रवत्वाधिकरणत्वमस्ति तर्हि अग्नि असंयुक्तस्यापि घृतस्य ग्रहणसम्भवात् तदन्तर्भावेण हेतोः साध्याभावति हेतोः विद्यमानत्वात् व्यभिचारः तद्वारणार्थं तत्र अत्यन्तानलसंयोगे सति इति विशेषणं दत्तम्। यदा अत्यन्तानलसंयोगे सति इति विशेषणं दीयते तर्हि अग्निसम्बद्धः अग्निसम्बद्धमेव किञ्चित् तत्र स्वीकार्यं तर्हि यदि जलादि प्रतिबन्धक असहितम् अग्निसम्बद्धञ्च यदा घृतं भवति तर्हि तत्र तु द्रवत्वस्य नाशः दृश्यते इत्यनेन तादृशघृते साध्याभावाधिकरणे
एतादृशस्य असति प्रतिबंधके अत्यन्तानल संयोगे सति इति आदि घटित हेतोर अभावात् नहि व्यभिचारः इति उच्यते। जातम् इत्यतः अनेन प्रथम किं सुवर्णं न पार्थिवम् इति जातम्। इदानीं न पार्थिवत्वं तर्हि किं जातम् एतावत् पर्यन्तं पार्थिवत्व अनुपपत्तेः इति पर्यन्तं जातम्। इदानीं तत्र पुनः तदनन्तरं किं श्रूयते खलु अनन्तरं तत्र पुनः तत् तैजसमित्यपि न पार्थिवम् इति साधितम् एतावत्पर्यन्तं पूर्वोक्तहेतुना तत्र पार्थिवत्वं न संभवति न पार्थिवम् इति साधितं किन्तु तत् तैजसमिति खलु साधनीयं तर्हि तस्य तदर्थमुच्यते पीतद्रव्य द्रवत्वनाशप्रतिबन्धकतया द्रवद्रव्यान्तरसिद्धौ द्रवद्रव्यान्तरम् इदानीं तत् तैजसम् इति कदा स्थापयितुं शक्यते यथा तमसः दशमद्रव्यत्ववेलायां तत्र आदौ द्रवत्वं द्रव्यत्वं तत्र साधयित्वा तदुत्तरं तस्य अतिरिक्तत्वं यथा वा साधितं प्रकृतेपि इदानीं पार्थिवत्वं न सम्भवति इत्युक्तं तर्हि यत् कारणमस्ति किं पीतिमगुरुत्वाश्रय पीतिमगुरुत्वाश्रय इत्यनेन सुवर्णमित्येव अभिप्रेतं तत्र पीतरूपं गुरुत्वं च अस्ति तद्वयं नास्ति इति नोच्यते किन्तु पीतिमगुरुत्वाश्रयीभूतं तत् द्रव यत् यः पदार्थः अस्ति सः पदार्थः द्रवत्वनाशप्रतिबन्धकीभूतद्रवद्रव्यान्तरेण संयुक्तः अस्ति तद्वशादेव तत्र द्रवत्वं न नश्यति इति वक्तव्यं नाम किं तत्र पूर्वमपि उक्तं मया सुवर्णं केवलं पार्थिवमित्यपि न सर्वांशे तैजसमित्यपि न द्वयमपि सर्वदा मिलित्वा एव भवति तर्हि तत्र द्रवत्वनाशप्रतिबन्धकतया किञ्चित् द्रव्यान्तरं विद्यते तच्च द्रव्यान्तरं तेज अतिरिक्तं द्रव्यं नैव न भवितुम् अर्हति इति साधनीयं तर्हि तत्र किम् आदौ किं कर्तव्यं द्रवद्रव्यान्तरमस्ति कीदृशद्रवद्रव्यान्तरं पीतद्रव्यद्रवत्वनाशप्रतिबन्धकीभूत नाम पीतरूपगुरुत्वाश्रयीभूत द्रव्यस्य द्रव्यगत द्रवत्वस्य नाशं प्रति प्रतिबन्धकीभूतं किञ्चित् द्रव्यान्तरं यत् द्रवत्वविशिष्टं नाम नैमित्तिकद्रवत्वविशिष्टं किञ्चित् द्रव्यान्तरमस्ति इति साधनीयं खलु तर्हि तत्र सिद्धौ इति पूर्वमुक्तं मूले नाम दीपिकायाम् उक्तं तत्र सिद्धिरित्यनेन अनुमितिरित्यभिप्रेत तर्हि तत्र अनुमानप्रयोगः कथं कार्यः इत्युक्तौ अत्र उच्यते द्रवद्रव्यान्तरसिद्धाविति अत्यन्तानलसंयोगी पीतिमाश्रयः नाम पीतरूपाश्रयः इति पक्षः अत्यन्त अनलसंयोगी पीतरूपाश्रयः पीतिमाश्रयः अथवा द्रवत्वनाशप्रतिबन्धकद्रवद्रव्यान्तरसंयुक्तः अत्यन्तानलसंयोगेऽपि अनुच्छिद्यमानद्रवत्वाधिकरणत्वे सति गुरुत्वात् इति गुरुत्वात् जलमध्यस्थघृतादिवत् इत्यनुमानेन तत्सिद्धिर्द्रष्टव्या इति तथा च अनेनानुमानेन पीतरूपाश्रयः यः पदार्थः अग्निसंयुक्तः पीतरूपाश्रयः यः पदार्थः अथवा यद्द्रव्यमस्ति तत् द्रवत्वनाश तद्गतद्रवत्वनाशकप्रति नाशं प्रति प्रतिबन्धकीभूतद्रवद्रव्यान्तरसंयुक्तमस्ति तद्द्रव्यम् इति साध्यते केन हेतुना
अरदि प्रतिबंधके अत्यंतानर संयोगे प्यनुच्छिद्यमान द्रवत्वाधिकरणत्वे सति गुरुत्वात् तत्र असदि प्रतिबंधके इति उक्तं तदपि वस्तुगत्य अस्ति इत्येव स्वीकर्तव्यम् अस्ति अत्यंतानर किन्तु नापेक्षते इति कृत्वा उक्तं अत्यंतानर संयोगे सत्यपि अनुच्छिद्यमान द्रवत्वाधिकरणत्वे सति गुरुत्वात् जलमध्यस्थघृतादिवत् इति तत्र इत्यनुमानेन द्रवद्रव्यांतरं सिद्ध्यति तत्र तर्हि तच्च द्रव्य द्रवद्रव्यांतरं किं भवितुम् अर्हति इति चेत् नैमित्तिक द्रवत्वाधिकरणतया जलत्वानुपपत्तेः नैमित्तिकेति तर्हि जलादिकमादाय अर्थान्तरपर्यवसानं वारयति तच्च द्रवद्रव्यांतरं जलम् इति वक्तुं नैव शक्यते किमर्थं तच्च द्रवद्रव्यांतरं यदस्ति तत् नैमित्तिक द्रवत्वाश्रयं आश्रयः अतः जलं न भवितुम् अर्हति जलत्वानुपपत्तेः अनन्तरं रूपं च अनुभूयते तत्र रूपवत्तया च तच्च द्रवद्रव्यान्तरं वायुवादिकं न भवितुम् अर्हति वायुवादिष्वनन्तर्भावात् तर्हि परिशेषः कस्य परिशेषः किम् अवशिष्टम् इत्युक्तौ तत्र तेजः एकमेव अवशिष्टम् अस्ति अतः परिशेषन्यायेन तच्च द्रवद्रव्यान्तरं तैजसं क्लुप्तद्रव्याणाम् असम्भवात् तत्र इति इत्यनेन किं जातम् पीति अत्यन्तानसंयोगे पीतिमाश्रयः यः पदार्थः सः द्रवद्रव्यान्तरसंयुक्तः इत्युक्तं खलु तच्च द्रवद्रव्यान्तरं तैजसमिति सिद्धं तेन किं सिद्धम् इदानीं तच्च द्रवद्रव्यान्तरं तैजसमित्यनेन सुवर्णं तैजसम् इति सिद्धम् अवगतं वा तर्हि आदौ पूर्वपक्षिणा तावत् पार्थिवत्वं साधितं तेजस्त्व अभावश्च साधितः इदानीम् आदौ अस्माभिः किं कृतं पार्थिवत्व अभावः साधितः केन हेतुना असति प्रतिबन्धके अत्यन्तानरसंयोगेऽपि अनुच्छिद्यमानद्रवत्वाधिकरणत्वादित्यनेन हेतुना पार्थिवत्वाभावः साधितः तदुत्तरं पीतिमगुरुत्वा किं पीति अत्यन्तानरसंयोगे सति संयोगी पीतिमाश्रयः इत्यादिना तत्र द्रवद्रव्यान्तरसंयुक्तत्वं संसाध्य तच्च द्रवद्रव्यान्तरं जलादिकं न भवितुमर्हति इत्यनेन तच्च परिशेषात् तैजसमेव भवति इत्यनेन तैजस्त्वं साधितम् एवं रीत्या सुवर्णं तैजसमिति सिद्धम् इति उच्यते तर्हि तत्र पीतरूपं तु अनुभूयते इत्यादिकं तु अस्ति भास्वरशुक्लरूपमेव स्यात् खलु इत्यादीनामपि निवारणम् इदानीं क्रियते ननु उष्णस्पर्श भास्वररूपयोः उपलब्ध्यभावेन सुवर्णस्य तैजस्त्वं तैजसत्वम् अथवा तैजसत्वम् अनुपपन्नम् इत्यत आह तस्येति तस्य उष्णस्पर्शभास्वररूपयोः उपष्टम्भकपार्थिवरूपस्पर्शाभ्यां प्रतिबन्धादनुपलब्धिः तस्मात् सुवर्णं तैजसमिति सिद्धं तस्येति प्रतिबन्धात् दोषविधया इत्यर्थः तथा च इन्द्रियेण किमर्थं सुवर्णं यदि तैजसं तर्हि सुवर्णगतभास्वरशुक्लरूपम् अथवा उष्णस्पर्शः कुतो वा नानुभूयते इत्युक्तौ तत्र इन्द्रियेण विषयाणां प्रत्यक्षे तत्र केचन प्रतिबन्धकाः अथवा दोषरूपेण प्रतिबन्धकानां तत्र भवति यथा साङ्ख्यकारिकासु उपलभ्यते अतिदूरात् सामीप्यात् इन्द्रिय उपघातात् इत्यादिना कश्च सप्तमकारिका इति तत्र अस्ति तत्र दोषाः परिगण्यन् दोषाणां परिगणना भवति तत्र अवरोधादपि अभिभवात् इति इत्यादिकमपि तत्र आगच्छति तर्हि इदानीं पश्यन्तु यथा वा किञ्चित् कश्चन घटः प्रकोष्ठे अस्ति नाम कुड्येन अभिभूतः कश्चन पदार्थः इति चिन्त्यतां तर्हि कुतः कुड्यात् पृष्ठभागे कुड्यस्य अथवा पृष्ठभागे विद्यमानः पदार्थः कुतो चक्षुषा न गृह्यते इत्युक्तौ कुड्येन व्यवहितत्वात् नाम कुड्येन अभिभूतत्वात् इत्यपि वक्तुं शक्य अभिभवादित्यपि वक्तुं शक्यते तर्हि अभिभूतत्वादपि विषयस्य प्रत्यक्षं न भवति इति तेन ज्ञायते
तद्वदेव प्रकृतेपि सुवर्णे यद्यपि उष्णस्पर्शः वा भास्वर शुक्लरूपं वा तैजस्त्वेन तैजसत्वादेव तत्र स्यातां नाम किन्तु तयोः अनुष्णाशीतस्पर्श पीतरूपाभ्याम् अभिभवात् तेषां ग्रहणं नाम चक्षुरिन्द्रियेण वा त्वगिन्द्रियेण वा तस्य रूपस्य तस्य स्पर्शस्य वा ग्रहणं न सम्भवति प्रतिबन्धकवशात् प्रतिबन्धकं तत्र अनम अभिभवनम् इति यदुक्तम् अवरोधनम् इति तत् तत्र दोषरूपेण अस्ति इत्यतः दोषस्य सद्भावात् विषयसम्बद्ध दोषस्य सद्भावात् नाम केचन दोषाः इन्द्रियेषु भवन्ति केचन विषयेषु भवन्ति अतः अत्र तु विषये दोषस्य सद्भावात् तत् सः विषयः तत्तदिन्द्रियेण नैव गृह्यते इत्यतः एव तेषां प्रत्यक्षं न भवति इति तस्य समाधानम् उच्यते तथा च अन्ततो गत्वा सुवर्णं तैजसम् इत्येव साधितम् अस्ति सन्ति वा यदि प्रश्नाः भवतु तर्हि पुनः परश्वः पश्यामः।